नमो नमः सर्वेभ्यः। अत्र भवतां सर्वमित्रगणानाम् अहं स्वागतं करोमि। श्रूयत् शुचारु जानामि। अद्य दिनस्य महत्त्वं बहु अस्ति। किमपि सूचयतु। न जानामि तर्हि अहं वदति। अद्य दिनस्य महत्त्वं अद्य दिन रक्षाबन्धन एव संस्कृतदिवसः अपि सन्ति। तर्हि वयं सुचारु जानाति। भारतीयदेशः अतीव प्राचीनदेशः अस्ति। तस्मात् भारतदेशे बहवः भाषाः सन्ति। तस्मात् संस्कृतभाषाः महत्त्वम् अपि अति अस्ति। संस्कृतभाषा सर्वभाषाणां जननी अस्ति। तर्हि वयं वदन्ति सर्वभाषाणां जननी संस्कृत एव। तस्मात् अद्य दिन अहं संस्कृतभाषागौरवं गायन्ति। मम देशो भारतं मम भाषा संस्कृतं जन्मभूमि अस्माकं भारतं भारतं। मम देशो भारतं मम भाषा संस्कृतं जन्मभूमि अस्माकं भारतं भारतं। तर्हि मित्र सर्वे अपि जानन्ति संस्कृतभाषा देवभाषा अपि सन्ति। तस्मात् वयं बालकः वयोवृद्धः सर्वे सुचारु संस्कृतं जानन्ति प्रयत्नं करोति। तर्हि अद्य दिनस्य महत्त्वम् अपि बहवः वदति। तस्मात् अहम् अद्य दिनः एकं सन्देशं देयम् इच्छति। संस्कृतभाषा सर्वभाषाणां जननी। तस्मात् गृहे गृहे वदति प्रयत्नं करोति। अस्तु। जय हिन्द जय भारत।